पुष्पायाश्च पुष्पिणे बृहस्पतिस्तु सूतास्तानां चन्द्रगुम्भसः फलं मनोरथबलं चक्रभोक्तप्रवर्धनम् तस्मात् सर्वमेस्यादशान्तं प्रयच्छते फलदानकल्पोऽस्तु सम्पूर्ण सकलफलावाप्तिरस्तु श्रीभद्रकाली समेत वीरेश्वरार्पणमस्तु ఆ పళ్ళెం కూర్చుని అందరూ వరుసగా ఒక్కొక్కరు రండి ఆ పళ్ళెం కూర్చుని అందరూ వరుసగా ఒక్కొక్కరు రండి ఇలా రండి ఆ స్వామివారి వెనకాల పళ్ళాన్ని పెట్టి ప్రదక్షిణ పూర్వకంగా వచ్చిన ప్లేస్లో కూర్చోండి ओम शुभमस्तु श्री महागणाधिपतये नमो नमः श्रीगुरुभ्यो नमः हरि ओम गणानान्वा गणपतिं भवामहे कविं कवीनाम् उपमश्रावस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आडस्पृण्वन्नोतिभिः दसादनं प्रणो देवीधरस्पदेवादेभिर्वाजनेवती देनामभित्रयवतु महाधरस्वत्यै नमः ओम मम अग्रे वर्चोभिहवेश्वस्त्वयं द्वेन्धानाः यन्नमन्दामृतसश्चतस्रस्त्वयाध्यक्षेण मृतनाजयम मम देवाविहवे सिन्धु सर्वैन्द्रावन्दामृतोदिष्टिरग्निः बह्यवातस्त्ववदाङ्गामे अस्मिन् मयि देवाद्रविडमाय जन्तां मय्यासेरस्तु मयि देवहूतिः दैत्याहोतारावनुषं हव्याकूत सत्यामनसो मे अस्तु येन मानिगाङ्कतमज्जनाहं विश्वदेवासोऽधिभोजता मे देवी एषडर्वेरणप्रणोद विश्वदेवासेवीर्यद्ब्रह्मस्महे प्रजयावादनो विर्मारधामित्वशिते सोमराजन् अग्निर्मण्यं प्रतिरजन् वरस्तादब्धा गोपाः परिपाहिनस्त्वं प्रत्यञ्जायन्दनगतः पुनस्ते वैशाम् चित्तं प्रबोधा विनाशनो धाताधातृणां भवनश्रेष्ठदुर्देवकोसवितारमभिमादिशाहो यमं यज्ञमुत्तरोभा यजमानं गर्धात् पुरुषशर्मयगुन्दस्यागपुरोहोतस्पुरक्षोदनः प्रजाति हरियश्वरुणजेन्द्रमालारेरुषोपामनादाः येन समत्रामते भवन्यन्द्राग्रभ्या मम बाधामहे तान् असवो रुद्रादित्यावपरिस्पृशं मोदरं चेत्तारमुधिराजमग्रन् अर्वाञ्चामिन्द्रा ममतो हवामहे योगोजिद्धनजितस्वदिर्याः यमन्नो यज्ञं वहवेजुरस्वास्ति कुर्मो हरिवो वेदनन्द्वा देवीं वाचमिदनेन देवास्तां विश्वरूपाः प्रसवो वदन्ति सा न मन्त्रेशमोर्जन्तुः नाधेनुर्वाकस्मानमतिष्ठदैतो इदं मुहूर्तशुभमुहूर्तोऽस्तु सुमुहूर्तकाले तत्समये सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यताफलसिद्धिरस्तु कुर्चण्डयाः फलनेर्याफला पुष्पायाश्च पुष्पणेः बृहस्पतिप्रचोदास्तानां जन्मगम्पतः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं निष्मानिष्पाजनम्यास्यामुदशान्तम् फलदानकल्पोक्तसम्पूर्णसकलफलावाप्तिरस्तु महागणाधिपतये नमः शुक्लाम्बरधरं विष्णुं सजवर्णो चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः परब्रह्मा तस्मै श्रीगुरवे नमः ज्ञानानन्दमयं देवं धर्मस्फटिकाकृतिम् आधारं सर्वविद्यानामधिग्रीवमुपास्महे गजाननं भूतगणाधिसेवितं गवित्थजम्भूभरसारभक्षणम् उमासुतं शोकविनाशकरणं नमामि विघ्नेश्वरपादपङ्कजम् वागर्धाविपसम्पृक्तो वागर्धः प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ भद्रकाली समेत वीरेश्वरस्वामिने नमः शुभमस्तु अपवित्रस्पवित्रो वा धर्मावस्थान्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं द्वार्क्याभ्यन्तरसुजिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः ॐ केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः विष्णु मधुसूदनाय विक्रमा वामनाय श्रीधराय दामोदराय नमः अनिरुद्धा पुरुषोत्तम दक्षिजा नारसिंहाच्युता जनार्दन उपेन्द्र हरे श्रीकृष्णाय नमः शिवनामरूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् दोषान्द्रवतो जयमङ्गलो नाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्दे परस्यामूर्तयस्तो जनार्दनः
दातारो धर्मसम्पदां लोकाभिरामो श्रीरामं भूजो भूजो नमाम्यहो सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी लक्ष्मीनारायणाभ्या नमः उमामहेश्वराभ्या नमः वाणीहिरण्यगर्भाभ्या नमः सचेवरन्दराभ्या नमः अरुन्धतवतिष्ठाभ्या नमः श्रीसीतारामाभ्या नमः सर्वेभ्यो महाजनेभ्यो नमः अयं मुहूर्तः शुभमुहूर्तस्तु प्राणाराजम्यावतिष्ठन्तो भूतपिशाचाहितो भूमिभारकाः यतेषां विरोधेन ब्रह्मकर्मसमारभे ॐ भूः ॐ भवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यो भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्यो देवसोमृतं ब्रह्मादुद्भवस्वरान् यजमानस्य ममोमातुर्दक्षयद्वारा परमेश्वरोद्दिश्य परमेश्वर प्रीत्यर्थं शुभाभ्यां सोमने मुहूर्तश्रीमहाविष्णोराज्ञया प्रवर्तमानस्याद्यं ब्रह्मणः विधे प्रार्धे स्वतमराकल्पे भैमस्कृतमन्वन्तरे कलयुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे मेरार् दक्षिणदिग्भागे श्रीशैलस्ईशान्यप्रदेशे भरद्वाजान्तर्भूता वृद्धकौतुकतीरे ब्रह्मणक्षेत्रे भद्राकाली समेत वीरेश्वर देवता सन्निधौ स्मृतवानव्यावहारिकचान्द्रमानेन श्री श्री क्रोधनाम संवत्सरे दक्षिणाग्ने हेमन्त्रतो पुष्यमासे शुक्लापक्षे भरतपतिथो वासरः भौमवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभदितो श्रीमान् परमशिवसगोत्रः भद्रकाली समेत वीरेश्वरस्वामिनां विधेयः धर्मपत्रे समेतः श्रीपदः परमशिवसगोत्रस्य भद्रकाली वीरेश्वरस्वामिनः तेजस्सम्पूर्णतः फलसिद्ध्यर्थं लोककल्याणार्थं गणमहिमा सिद्ध्यर्थं చెప్పాను బతుకున్నా తో అందరూ కూడా నిశ్శబ్దంగా ఉండాలి. అందరు గోత్రాల పేర్లు వరుసగా చదువుతారండి. ఈరోజు ఏదైతే సంకల్పంతో స్వామివారి కళ్యాణ మహోత్సవంలో పాల్గొంటున్నారో ఒకసారి మనస్సులో సంకల్పాన్ని ధ్యానం చేసుకుంటూ కళ్యాణం అంతా కూడా ఆద్యంతం తిలకించవలసిందిగా కోరుతున్నాం. ఓం సజమానో జమానస్యాద్రిమాన్ పైడబాలగోత్ర సాయి రఘురామ్ నామధేయ పైడబాలగోత్రస్య సాయి రఘురామ్ నామధేస్య సుత్తర వివాహ సిద్ధ్యర్థం మారిట్లగోత్ర వెంకట సాయి మనోజనామధేయ మార్ ధర్మపత్ని సమేత మారిట్లగోత్రస్య వెంకట సాయి మనోజనామధేస్య ఆయురారోగ్యస్వర్యాభివృద్ధ్యర్థం బోధర్మాన్ మడబలగోత్ర ज्ञानसाई किरण्नामधेयः मडबलगोत्रस्य ज्ञानसाई किरण्नामधेयस्य उद्योगाभिवृद्ध्यर्थं निर्माण गौणीसगोत्रः नागवेंकट ब्रह्मलिंगेश्वर बापनशर्मनामधेयः गौणीसगोत्रस्य नागवेंकट ब्रह्मलिंगेश्वर बापनशर्मनामधेयस्य सत्तर विवाह सिद्ध्यर्थं चिरञ्जीवी एडिट्लगोत्रः संजीव चौधरी नामधेयः एडिट्लगोत्रस्य संजीव चौधरी नामधेयस्य गण विद्याभिवृद्ध्यर्थं निर्माण श्रीलकलगोत्रः वीर वेंकट सत्य मल्लिकार्जुन राघवेंद्र राजनामधेयः धर्मपत्नी समेतः श्रीलकलगोत्रस्य वीर वेंकट सत्य मल्लिकार्जुन राघवेंद्र राजनामधेयस्य सत्वर सुपुत्रावाप्त्यर्थं निर्माण नागेश्वरगोत्रः तारकेश्वरराव नामधेयः निर्माण नागेश्वरगोत्रस्य तारकेश्वरराव नामधेयस्य सत्वर विवाह सिद्ध्यर्थं पैडबालगोत्रः प्रवीणकुमार नामधेयः पैडबालगोत्रस्य प्रवीणकुमार नामधेयस्य सत्वर विवाह सिद्ध्यर्थं निर्माण वज्रालगोत्रः अखिलेश नामधेयः वज्रालगोत्रस्य अखिलेश नामधेयस्य सत्वर विवाह सिद्ध्यर्थं कुमारी पशुपुराळगोत्रवती रेणुकादेवी नामधेवती पशुपुराळगोत्रवत्याः रेणुकादेवी नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं चिरञ्जीवी कौणीसगोत्रः मैत्री नामधेयः कौणीसगोत्रस्य मैत्री नामधेयस्य उन्नत उद्योगाभिवृद्ध्यर्थं कुमारी पैडबालगोत्रवती साई सौम्या नामधेवती पैडबालगोत्रवत्याः साई सौम्या नामधेवत्याः सत्वर विवाह सिद्ध्यर्थं निर्माण पैडबालगोत्रः श्रीनिवास नामधेयः पैडबालगोत्रस्य श्रीनिवास नामधेयस्य सत्तर विवाह सिद्ध्यर्थं कुमारी रघुकुलगोत्रवती पूर्णिमा नामधेवती रघुकुलगोत्रवत्याः पूर्णिमा नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं निर्माण कौणीसगोत्रः रवितेजा नामधेयः कौणीसगोत्रस्य रवितेजा नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण नागमहामुनिगोत्रः शिवकुमार नामधेयः नागमहामुनिगोत्रस्य शिवकुमार नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण बुद्रुगलगोत्रः संतोषकुमार नामधेयः बुद्रुगलगोत्रस्य संतोष कुमार नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण आत्रेयसगोत्रः शरश्चंद्रा नामधेयः आत्रेयसगोत्रस्य शरश्चंद्रा नामधेयस्य सत्तर विवाह सिद्ध्यर्थं कुमारी कंचलगोत्रवती लक्ष्मी निखिता नामधेवती कंचलगोत्रवत्याः लक्ष्मी निखिता नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं निर्माण अयोध्यगोत्रः
श्रीनिवासुलो नामधेयः धर्मपत्नी समेतः अयोध्यगोत्रस्य श्रीनिवासुलो नामधेयस्य सत्वर सुपुत्रावाप्त्यर्थं निर्माण बैडबालगोत्रः विनयकुमार नामधेयः बैडबालगोत्रस्य विनयकुमार नामधेयस्य सत्वर विवाह सिद्ध्यर्थं कुमारी यजुरी गोत्रवती प्रतिमादेवी नामधेवती यजुरी गोत्रवत्याः प्रतिमादेवी नामधेवत्याः सत्वर विवाह सिद्ध्यर्थं निर्माण अड्डनोळ गोत्रः मल्लिकार्जुन नामधेयः अड्डनोळ गोत्रस्य मल्लिकार्जुन नामधेयस्य सत्वर विवाह सिद्ध्यर्थं निर्माण तामसबालगोत्रः साई श्रीनिवास रेड्डी नामधेयः तामसबालगोत्रस्य साई श्रीनिवास रेड्डी नामधेयस्य सत्वर विवाह सिद्ध्यर्थं कुमारी वैष्णगोत्रपति वैष्णवी नामधेवती वैष्णगोत्रवत्याः वैष्णवी విత్తనాల వైష్ణగోత్రం వైష్ణవేనమ్మ పేరు కుమారి వైష్ణగోత్రపతి వైష్ణవే నామధేవతి వైష్ణగోత్రపత్యాः వైష్ణవే నామధేవత్యాः సత్తర వివాహ సిద్ధ్యర్థం నిర్మాణ లక్షలాదిగోత్రः అశోక్ కుమార్ నామధేయः లక్షలాదిగోత్రస్య అశోక్ కుమార్ నామధేయస్య సత్తర వివాహ సిద్ధ్యర్థం చిరంజీవి శ్రీవత్సగోత్రः దుర్గా పవన శ్రీరామ నామధేయः శ్రీవత్సగోత్రస్య దుర్గా పవన శ్రీరామ నామధేయస్య ఖండ విద్యాభివృద్ధ్యర్థం నిర్మాణ వాధులసగోత్రः अनिल कुमार नामधेयः वादुलसगोत्रस्य अनिल कुमार नामधेयस्य सत्तराय विवाह सिद्ध्यर्थं निर्माण सांडिल्यसगोत्रः वेंकटरामाय हरिहर कुमार शास्त्री नामधेयः धर्मपत्नी समेतः सांडिल्यसगोत्रस्य वेंकटरामाय हरिहर कुमार शास्त्री नामधेयस्य उन्नत उद्योगाभिवृद्ध्यर्थं कुमारी तुल्य महामनगोत्रवती श्रुति नामधेवती तुल्य महामनगोत्रवत्याः श्रुति नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं निर्माण कौणीसगोत्रः गिरीश सिद्धार्था नामधेयः कौणीसगोत्रस्य गिरीश सिद्धार्था नामधेयस्य सत्तर विवाह सिद्ध्यर्थं कुमारी बैडबालगोत्रवती स्वाति नामधेवती बैडबालगोत्रवत्याः स्वाति नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं निर्माण बैडबल्यगोत्रः शिवभीमुडो नामधेयः बैडबल्यगोत्रस्य शिवभीमुडो नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण रामानुजगोत्रः अनिरुद्धनामधेयः रामानुजगोत्रस्य अनिरुद्धनामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण कौणिन्याय महर्षिगोत्रः अनिलकुमार नामधेयः कौणीय महर्षिगोत्रस्य अनिलकुमार नामधेयस्य यजमानस्य अन्योन्यदाम्पत्य सिद्ध्यर्थं कुमारी कौणीयगोत्रवती नागश्रीशा नामधेवती कौणीयगोत्रवत्याः नागश्रीशा नामधेवत्याः सत्तर विवाह सिद्ध्यर्थं निर्माण चोल्लङ्गिगोत्रः नागवेंकटलक्ष्मी मणिसिरिमला शुभभवानी नामधेवती उच्चारंడి चोल्लंगी गोत्रम नागवेंकटलक्ष्मी मणिसिरिमला शुभभवानी गाరు ఎవరు ఎవరి పేరమ్మది మీ పేరా ఆయన పేరా श्रीमान चोल्लंगी गोत्रः नागवेंकटलक्ष्मी मणिसिरिमला शुभभवानी नामधेवत्याः चोल्लंगी गोत्रवत्याः नागवेंकटलक्ष्मी श्रीमणि श्रीमला शुभभवानी नामधेवत्याः यजमानस्य अन्योन्यदाम्पत्य सिद्ध्यर्थं श्रीमान श्रीवत्सगोत्रः श्रीहर्षा नामधेयः श्रीवत्सगोत्रस्य श्रीहर्षा नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण सनातनगोत्रः साईकिरण नामधेयः धर्मपत्नी समेतः सनातनगोत्रस्य साईकिरण नामधेयस्य सत्तर सुपुत्रावाप्त्यर्थं काशीगोत्रः सूर्यचंद्र वरप्रसाद नामधेयः काशीगोत्रस्य सूर्यचंद्राय वरप्रसाद नामधेयस्य सत्तर विवाह सिद्ध्यर्थं निर्माण पैडबल्लगोत्रः रामनागवेंकट गंगराजेश नामधेयः पैडबल्लगोत्रस्य रामवेंकटाय ओम राम नाग वेंकट गंगराजेश नामधेयस्य सत्तर विवाह सिद्ध्यर्थं श्रीमती ऋषिपालगोत्रवती सुनीता श्रीनिवास नामधेयः देवती ऋषिपालगोत्रवत्याः सुनीता श्रीनिवास नामधेवत्याः सत्वर सुपुत्रावाप्त्यर्थं चिरंजीवी नागुलगोत्रः कुमार संपत् नामधेयः नागुलगोत्रस्य कुमार संपत् नामधेयस्य अखंड विद्याभिवृद्ध्यर्थं मार्कंडेय गोत्रः सुधाकर राव नामधेयः मार्कंडेय गोत्रस्य सुधाकर राव नामधेयस्य सत्तर विवाह सिद्ध्यर्थं लोहितसगोत्रः श्री श्रीनिवासाय साई कृष्णमोहन नामधेयः लोहितसगोत्रस्य श्री श्रीनिवास साई कृष्णमोहन नामधेयस्य सत्तर विवाह सिद्ध्यर्थं विनिगळ्ळगोत्रः शशिधर रेड्डी नामधेयः विनिगळ्ळगोत्रस्य शशिधर रेड्डी नामधेयस्य सत्तर विवाह सिद्ध्यर्थं आत्रेयसगोत्रः नागकनक सूर्यवेंकटाय आरुद्र संजय कुमार शर्मा नामधेयः आत्रेयसगोत्रस्य नागकनक सूर्यवेंकटा आरुद्र संजय कुमार शर्मा नामधेयस्य सत्तर विवाह सिद्ध्यर्थं जनकुल्लगोत्रः रूपा शंकरराजो नामधेयः जनकुल्लगोत्रस्य रूपा शंकरराज नामधेयस्य सत्तर विवाह सिद्ध्यर्थं आरवल्यगोत्रः वेंकटाय नागसाई हरीश नामधेयः आरवल्यगोत्रस्य वेंकटनागसाई हरीश नामधेयस्य सत्तर विवाह सिद्ध्यर्थं
कौणीयसगोत्रः श्रीरामस्वामीनामधेयः कौणीयसगोत्रस्य श्रीरामस्वामीनामधेयस्य सत्वरविवाहसिद्ध्यर्थं हरदसगोत्रः श्रीकल्याणनामधेयः धर्मपत्नीसमेतः हरदसगोत्रस्य श्रीकल्याणनामधेयस्य सत्वरसुपुत्रावाप्त्यर्थं श्रीमान् हरदसगोत्रः साई श्री हर्षानामधेयः धर्मपत्नी समेतः हरदसगोत्रस्य साई श्री हर्षानामधेयस्य उन्नत उद्योगाभिवृद्ध्यर्थं गरन्दिसलगोत्रः संतोष कुमार नामधेयः धर्मपत्नी समेतः गरन्दिसलगोत्रस्य संतोष कुमार नामधेयस्य यजमानस्य ऋणविमोचनसिद्ध्यर्थं श्रीमान् हंपोळ्ळगोत्रः जयपाल रेड्डी नामधेयः हंपोळ्ळगोत्रस्य जयपाल रेड्डी नामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारी कंचल्लगोत्रपतीं सूर्यपद्मिनी नामधेवतीं कंचल्लगोत्रपत्याः सूर्यपद्मिनी नामधेवत्याः शीघ्रमेव सत्वराय उन्नत उद्योगाभिवृद्ध्यर्थं श्रीमान् विक्रमः महर्षिगोत्रः रमणीया नामधेयः विक्रम महर्षिगोत्रस्य रमणीया नामधेयस्य सत्वरविवाहसिद्ध्यर्थं श्रीमान् पैडबालगोत्रः वीर वेंकट साईराम त्रिमूर्तिलो नामधेयः धर्मपत्नी समेतः पैडबालगोत्रस्य वीर वेंकट साईराम त्रिमूर्तिलो नामधेयस्य नूतन गृहारंभसिद्ध्यर्थं श्रीमान् कमलस्य गोत्रः कुमारीं कमलस्य गोत्रपतीं रेश्मिका नामधेवतीं कमलस्य गोत्रपत्याः रेश्मिका नामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारी गन्धसरिगोत्रपतीं गीताञ्जली नामधेवतीं गन्धसरिगोत्रपत्याः गीताञ्जली नामधेवत्याः सत्वरविवाहसिद्ध्यर्थं श्रीमान् लोहितसगोत्रः सत्यनारायणानामधेयः लोहितसगोत्रस्य सत्यनारायणानामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारी मिदुर्गलगोत्रपतीं रत्नसाई श्रीनामधेवतीं मिदुर्गलगोत्रपत्याः रत्नसाई श्रीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं चिरंजीवी वारुधूलसगोत्रः तरुण राज श्रीराम नामधेयः वारुधूलसगोत्रस्य तरुण राज श्रीराम नामधेयस्य अखंड विद्याभिवृद्ध्यर्थं कुमारी कनकपालगोत्रपतीं नागवीर विजयदुर्गा नामधेवतीं कनकपालगोत्रपत्याः नागवीर विजयदुर्गा नामधेवत्याः सत्वरविवाहसिद्ध्यर्थं रण्टशिलगोत्रः रेड्डी नागसाई रामगुप्ता नामधेयः रण्टशिलगोत्रस्य रेड्डी नागसाई रामगुप्ता नामधेयस्य सत्वरविवाहसिद्ध्यर्थं पैडबालगोत्रः तरुणराजनामधेयः धर्मपत्नी समेतः पैडबालगोत्रस्य तरुणराजनामधेयस्य उन्नत उद्योगाभिवृद्ध्यर्थं चिरंजीवीं धैनीलगोत्रः साई निखिलनामधेयः दैनीलगोत्रस्य साई निखिलनामधेयस्य H1B वीसा प्राप्त्यर्थं यजमानस्य मनस्संकल्पसिद्ध्यर्थं श्रीमान् मुसुनोळ्ळगोत्रः साई समीरनामधेयः मुसुनोळ्ळगोत्रस्य साई समीरनामधेयस्य सत्वरविवाहसिद्ध्यर्थं श्रीमान् वसिष्ठसगोत्रः वेङ्कटवंशीकृष्णराजनामधेयः वैष्ठगोत्रस्य वेङ्कटवंशीकृष्णराजनामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारी राजपालगोत्रपतीं श्रीलेखानामधेवतीं राजपालगोत्रपत्याः श्रीलेखानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं पैडबालगोत्रः वेङ्कटगणेशनामधेयः पैडबालगोत्रस्य वेङ्कटगणेशनामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारीं कन्निगेळ्ळगोत्रपतीं नागशिरीषानामधेवतीं कन्निगेळ्ळगोत्रपत्याः नागशिरीषानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारी मार्कण्डेयगोत्रपतीं सन्ध्याश्रावणीनामधेवतीं मार्कण्डेयगोत्रपत्याः सन्ध्याश्रावणीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं पैडबालगोत्रः रणदीपनामधेयः पैडबालगोत्रस्य रणदीपनामधेयस्य सत्वरविवाहसिद्ध्यर्थं काश्यपसगोत्रः षण्मुख मणिकण्ठ सत्यदीपकनामधेयः काश्यपसगोत्रस्य षण्मुख मणिकण्ठ सत्यदीपकनामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारीं वल्लवलगोत्रपतीं गंगा जयश्रीनामधेवतीं वल्लवलगोत्रपत्याः गंगा जयश्रीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं पैडबालगोत्रः सतीशनामधेयः पैडबालगोत्रस्य सतीशनामधेयस्य सत्वरविवाहसिद्ध्यर्थं कुमारीं कौणीयसगोत्रपतीं वेङ्कटलक्ष्मी तन्मयीनामधेवतीं कौणीयसगोत्रपत्याः वेङ्कटलक्ष्मीं तन्मयीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं श्रीमती गौतमसगोत्रपतीं पद्मश्रीषानामधेवतीं गौतमसगोत्रपत्याः पद्मश्रीषानामधेवत्याः संपूर्ण आरोग्यतासिद्ध्यर्थं श्रीमान् रेचल्लगोत्रः सत्यनारायणानामधेयः धर्मपत्नी समेतः रेचल्लगोत्रस्य सत्यनारायणानामधेयस्य यजमानस्य नूतन गृहनिर्माणसिद्ध्यर्थं श्रीमान्
जलनिधिगोत्रः ताताजीनामधेयः जलनिधिगोत्रस्यां ताताजीनामधेयस्यां सत्वरविवाहसिद्ध्यर्थं कुमारीं रघुकुलगोत्रवतीं गोवलक्ष्मीनामधेवतीं रघुकुलगोत्रवत्याः गोवलक्ष्मीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं चडुकुनोळ्ळगोत्रः हरिश्चन्द्रप्रसादनामधेयः धर्मपत्नी समेतः चडुकुनोळ्ळगोत्रस्यां हरिश्चन्द्रप्रसादनामधेयस्यां यजमानस्य ऋणविमोचनसिद्ध्यर्थं श्रीमतीं अक्षन्तलगोत्रवतीं विजयलक्ष्मीनामधेवतीं अक्षन्तलगोत्रवत्याः विजयलक्ष्मीनामधेवत्याः उन्नत उद्योगाभिवृद्ध्यर्थं श्रीमान् अंबरंबरगोत्रः किरणकुमारनामधेयः अंबरंबरगोत्रस्यां किरणकुमारनामधेयस्यां सत्वरविवाहसिद्ध्यर्थं कुमारीं कश्यपगोत्रवतीं श्रीश्वेतानामधेवतीं कश्यपगोत्रवत्याः श्रीश्वेतानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारी कौणीयगोत्रवतीं दुर्गामौनिकानामधेवतीं कौणीयगोत्रवत्याः दुर्गामौनिकानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारी नाभिल्लगोत्रवतीं सुमणीनामधेवतीं नाभिल्लगोत्रवत्याः सुमणीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं श्रीमान् स्यालावतसगोत्रः वेंकट रमेश कुमार नामधेयः स्यालावतसगोत्रस्यां वेंकटां रमेश कुमार नामधेयस्यां धर्मपत्नी समेतस्याः सह कुटुम्बस्यां श्रीमान् कसन्तपालगोत्रः गंगाराव नामधेयः धर्मपत्नी समेतः कसन्तपालगोत्रस्यां गंगाराव नामधेयस्यां यजमानस्या मनस्संकल्पसिद्ध्यर्थं श्रीमान् श्रीलकलगोत्रः उदय श्रीनिवास सुब्बाराव नामधेयः श्रीलकलगोत्रस्यां उदय श्रीनिवास सुब्बाराव नामधेयस्यां तत्परविवाहसिद्ध्यर्थं कुमारी श्रीमान् शाण्डिल्यसगोत्रः इमां सूनामधेयः शाण्डिल्यसगोत्रस्यां इमां सूनामधेयस्यां सत्वरविवाहसिद्ध्यर्थं कुमारी बीरवल्लिगोत्रवतीं रेश्मानामधेवतीं बीरवल्लिगोत्रवत्याः रेश्मानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारीं कौणीयसगोत्रवतीं सृजनानामधेवतीं कौणीयसगोत्रवत्याः सृजनानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारी कौणीयसगोत्रवतीं साई वैष्णवीनामधेवतीं कौणीयसगोत्रवत्याः साई वैष्णवीनामधेवत्याः सत्वरविवाहसिद्ध्यर्थं कुमारीं गंगगोत्रवतीं स्वातीनामधेवतीं गंगगोत्रवत्याः स्वातीनामधेवत्याः शीघ्रमेव सत्वरां विवाहसिद्ध्यर्थं अधिदेवता प्रत्ययदेवता सहितादित्याद्रमग्रह मध्ये अंगारकदोषनिवृत्त्यर्थं चिरंजीवीं पडिगशिलगोत्रः वेंकट सत्यां शेषसायी श्रीनामधेयः पडिगशिलगोत्रस्यां वेंकट सत्यां शेषसायी श्रीनामधेवत्याः मनस्संकल्पसिद्ध्यर्थं पैडबालगोत्रः दिनेश नामधेयः पैडबालगोत्रस्यां दिनेश नामधेयस्यां सत्वरविवाहसिद्ध्यर्थं कुमारीं शिवगोत्रवतीं रेणुकानामधेवतीं शिवगोत्रवत्याः रेणुकानामधेवत्याः सत्वरविवाहसिद्ध्यर्थं श्रीमान् तुल्यमहामनिगोत्रः विक्रम सूर्यकुमारनामधेयः तुल्यमहामनिगोत्रस्यां विक्रम सूर्यकुमारनामधेयस्यां सत्वरविवाहसिद्ध्यर्थं श्रीमान् पशुपुराळगोत्रः श्रीनिवासनामधेयः धर्मपत्नी समेतः पशुपुराळगोत्रस्यां श्रीनिवासनामधेयस्यां यजमानस्य व्यवसायाभिवृद्ध्यर्थं श्रीमान् सजमानोजमानस्यां कौणीयसगोत्रः उमापतीनामधेयः धर्मपत्नी समेतः कौणीयसगोत्रस्यां उमापतीनामधेयस्यां धर्मपत्नी समेतस्यां यजमानस्य सहकुटुम्बस्य सपुत्रकस्यां सपुत्रिकस्य सपौत्रकस्य सभरात्रकस्यां सभान्धवस्यां सपरिवारकस्यां क्षेमस्थैर्धैर्यां विजभयायुरारोग्यस्पर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाय चतुर्पदपुरुषार्थफलसिद्ध्यर्थं भद्रकाली वीरेश्वरस्वामदेवतानुग्रहप्रदानेन यजमानस्यां वृत्तिव्यापारव्यवसाय उद्योग विद्याविवाह तत्सन्तान सौभाग्य शुभफलादीं सर्वकार्यानुकूलताफलसिद्ध्यर्थं सकलश्रेयोभिवृद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं वंशाभिवृद्ध्यर्थं यजमानस्य मनस्संकल्पसिद्ध्यर्थं सकलश्रेयोभिवृद्ध्यर्थं दिव्यकल्याणाख्यं कर्मकरिष्मान्वित्वेन तदादौ शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थाय अभ्युदयार्थं च महाजनैः सह हस्तपुञ्जाः वाचनं गरिष्ये आदौ निर्विघ्नप्रथमाद्यर्थं श्रीमहागणाधिपतिपूजा अङ्गरिष्ये तदङ्गकलशाराधनं गरिष्ये कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाधृतः मूले तत्र सुतो ब्रह्मा मध्ये मातृगणाद्वृताः मुक्षोदसागराः सर्वे सप्तद्वीपावसुन्धराः अर्घ्यवेदोऽथ यजुर्वेदः सामवेदो यथर्वणः अङ्गैः सहिताः सर्वे कलशामुसमाधृताः कलशे गन्धपुष्पाक्षतान् निक्षिप्य हस्तेनाच्छाद्य
ओम आपो वा इदकं सर्वं विश्वभूतान्याप प्राणावा आपसव आपोर्नमापो अमृतमाप सम्राडापो विराडापस्पराडापश्चन्दाकुष्क्यापो ज्योतिकुष्क्यापो जोगुष्क्याप सत्यभाप सर्वा देवताय आपो भूर्भुवस्वरापो ओम वैं गंगे जयमुने चैव गोदावरी नर्मदे शुद्धकावेरी स्मरसन्निधिं गुरु श्री महागणाधिपतिपूजार्थं धृतक्षयकारकाः जलशोधकेनाय देवं वैं आत्मार्घ्य संप्रोक्ष्याय पूजाद्रव्याणि संप्रोक्ष्याय वसुनीते पुरस्मासु चक्षुः पुनः प्राणमेहनो देह भोगं वै जोक्पस्येम सूर्यमुच्चरन्तापनपदे मृळया स्वस्तिः अमृतं वै प्राणाय अमृतमाभ प्राणानेवेतास्तानं वैदे श्रीमहागणाधिपतिं साङ्गं सायुधं सवाहनं सशक्तिपत्नी पुत्रपरवार्धमेतं गणपतिमावाहयामि स्थापयामि पूजयामि गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपवस्त्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाय आनशृण्वन्नोतभस्वेदसादनं श्रीमहागणाधिपतये नमः ध्यायामि आवाहयामि नवरत्नखचिताय सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि आपोहिष्टामि भोस्तान्वृद्धे धातनाय महेरणाय चक्षते योपस्य पदमोर्धः तस्य भाजयते अनः कुसुतेरवमातरः तस्मा अरङ्गमाभव यस्य क्षया जनपथाय आपो जनयथा जनः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरशुद्धाय आचमनीयं समर्पयामि अभिवस्त्रा सवतरान्यर्षाभिधेनु सुधुगाः पूजमानः अभितन्द्राभृतवदरण्याभस्पा अर्धनो देवसोमाय वस्त्रैकिं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरुस्तादु आयुष्यमग्रियं प्रथमं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थं पुष्पान् समर्पयामि गन्धत्वारां दुरादरुषां नित्यपुष्टां करीषणीं वैं ईश्वरीकं सर्वभूतानां तां यफपये श्रियं दिव्यश्री चन्दनं समर्पयामि आयनेते परायणे दुर्भा आरोहन्तु पुष्पणीः हरदाश्च पुण्डरीकानि समुद्रस्य गुरुहायुमे अलङ्करणार्थं दूर्वाक्षतैः पूजयामि अक्षतैः पूजयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाधिपाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं सूर्पकर्णाय नमः ओं हिरम्बाय नमः ओं स्कन्दपूर्वजाय नमः श्रीमहागणाधिपतये नमो नमः सर्वसिद्धिप्रदायकाय नमः षोडशनामभिः पूजान् समर्पयामि धूपमाग्रापयामि वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आग्रे सर्वदेवानां धूपोऽयं प्रदोह्यतां धूपमाग्रापयामि साध्यं द्रवर्त्यसंयुक्तमन्यना योजितं प्रियं गुरुहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रगच्छामि देवाय परमात्मने त्राह्यमान्नरकाद्घोरातुः दिव्यार्चोत्रणवोस्तुते साक्षात् दीपं दर्शयामि धूपदीपानन्तरशुद्धाय आचमनीयं समर्पयामि नैवेद्यं ददाति ॐ भूर्भुवस्सुवः उत्सवतरपरे ऐङ्ग्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अर्धन्तवा सत्येन परिषिञ्चामि अमृतमस्तोमृतो वस्त्रणमसीं श्रीमहागणाधिपतये नमः कदलीफलनिवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसीम् उत्तरावो समर्पयामि स्तो प्रक्षालयामि पादो प्रक्षालयामि शुद्धा आचमनीयं समर्पयामि उगे बलयस्य कर्पूरैर्नागवल्लीं दलैर्युतं मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रदोह्यतां श्रीमहागणाधिपतये नमः ताम्बूलं समर्पयामि गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपवस्त्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाय आनशृण्वन्नोतभस्वेदसादनं श्रीमहागणाधिपतये नमः सुवर्णमन्त्रपुष्पं समर्पयामि सुमुखस्तेकदन्तस्य कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपाय धूमकेतुर्गणाध्यक्षपालचन्द्रो गजाननः वक्रदन्तसूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतरनामानि यप्पडे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते श्रीमहागणाधिपतये नमः प्रार्थनापूर्वकनमस्कारान् समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देवाय परिपूर्णं तदस्तुते अनया ध्यानवाहनादि षोडशोपचारबुद्ध्या च भगवान् सर्वात्मकः श्रीमहागणाधिपति सुप्रेतसुव्रतन्नो व्रतो भूत्वा उत्तरे शुभकर्मण्य विक्रमस्तु भवन्तो ब्रवन्तु उत्तरे शुभकर्मण्य विक्रमस्तु
श्री महागणाधिपति प्रसादं शिरसा गृह्णामि सहस्रपरमादेवीं शतमूलाशताङ्कुरां सर्वगं मृतमे पापं दूर्वां दुष्पप्रणासरीं गणपति प्रसाद सिद्धिरस्तु यज्ञेन यज्ञमेन देवास्तान धर्मान् प्रथमान्यासन्धे देहनाकं मह्यमानः सजन्ते तत्र पूर्वे साध्यास्तन्त देवाः गणपतिपथास्तानं प्रवेशयामि क्षेमार्धे पुनरागमनाय च ओं क्षेमार्धे पुनरागमनाय च अया कल्याण महोत्सవంలో భాగంగా స్వామివారి కన్యావరణ నిమిత్తం ఒక 50 రూపాయలు తీసి చేతితో పట్టుకోండి. మీ దగ్గరికి వస్తారు బ్రాహ్మణులు, ఒక 50 రూపాయలు తీసి చేతితో పట్టుకోండి. ఓం క్షేమార్థే పునరాగమనాయ జాయం సర్వేషాం మహాజనానాం శ్రీ మహావిష్ణుస్వరూపాణాం బ్రాహ్మణానాం సర్వధర్మాన్యాసనాని సుఖాసనాని సర్వైర్దేవేక్షణక్రీడాం ధా ప్రాప్నువంతు భవంతః ప్రాప్నువామః పుణ్యాహం దీర్ఘమాయురస్తు. सरस्वभिमन्त्रया शिवा आपस्सन्तु कलशेष्विभमन्त्रयां सौमनस्यवस्तु हृदयेष्विभमन्त्रयाम् अपौपस्पृश्याम् अक्षतं जारिष्टं जास्तु अक्षतपराचतप्रेमेधासु वर्चदार्चन्दपुत्रकाम् उत पुरणदुष्टवचदाम् अक्षतपराचदाम् अक्षतापान्धुं गन्धद्वारां दुरादुरुषां नित्यपुष्टां करेषणीं ईश्वरीकं सर्वभूतानां तामेव पये श्रियं गन्धापान्धुम् आयनेते परायने दुर्वारोहन्तु पुष्पणीः हरदाश्च पुण्डरीकारे समुद्रस्य गुरुहाय मे पुष्पाणि बान्धुं सममङ्गल्यं चास्तु वस्त्रे समस्तु प्रजापतिक्रीडागं सान्तरस्तु यज्ञक्रियाग्रं कर्मारम्भाः शुभाशोभना प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा भवद्वृणजातः पुण्यं पुण्याहमाजिष्के वाच्यतां भद्रं जन्मे विष्णुयाम देवाः भद्रं वस्केमाक्षपरत्राः स्तुष्टवागमस्तरोभिः. ओम दिशेमदेवहितंजदायुः द्रविडोदात्रविडसस्तुरस्किद्रविडोदात्ररस्किप्रियं सितो द्रविडोदा वीरवती विष्णुनाद्रविडोदारासदे दीर्घमायुः सविदाश्चादात् सविदाप्रस्तात् सविदोत्तरात्तात् सविदाधरात्तात् सवितानः सवित सर्वदा आदं सवितारो रासदां दीर्घमायुः नवो नवो भवति जातमानोऽह्नः कीदृशमेत्यग्रे भावं देवेभ्यो दीर्घमायुः आप जेवसे दीर्घायुवादवर्चसे स्वाहदा कीर्णामन्यमानामृत्यं मृत्योजो हविमे जातवेद यशो अस्मासुधे प्रजाभिरग्रेमस्यामस्मै सुकृते जातवेदो लोकमुद्रे कुलवस्यानं विश्वरगुं सुकृतं वेरवन्तं गोविन्दनोरेण्यसुधे स्वस्तिं वा सञ्जाविदुषः प्रजामाजं धनं जा दीर्घमायुरस्तमनस्समाधीयतां सबाह्यतमनसस्मां प्रसिद्धं भवन्तः प्रसन्नाः स्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरत्तविघ्नमस्त्वायुष्यमस्त्वारोग्यमस्तु स्वस्तितं कर्मास्तु कर्म समृद्धिरस्तु पुत्र समृद्धिरस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु धनधान्य समृद्धिरस्तु कलशेरीशानिदेशे अरिष्टनिरसनमस्तु यत्त्वा तत्प्रतिहतमस्तु पूर्वप्रशे श्रेयस्तदसुप्राङ्गारकबुधप्रहास्पतिराहुकेतसोमसहित आदित्यपुरोघातृपेत्रः प्रियन्तां तिथिकरणमहोप्यर्पणक्षत्रदेवतां प्रियन्तां नैर्देशे सञ्चिन्तो शाम्यन्तो घोराणि शाम्यन्तो पापानि शाम्यन्तो यतयः पूर्वकलशे शुभानिवृद्धन्तां शुभार्थमस्सन्तो शुभापोषधेः सन्तो शुभावर्णस्पतयः सन्तो होरात्रशुभस्कादात्तरो शुभाकर्मण्यविघ्नमस्तु उत्तरोत्तर शुभाक्रिया सम्मद्युक्तामग्निप्रोगा विश्वेदेवाश्च बाह्यश्वरेन्द्रोगा पात्रस्प्रियन्तां इंद्रपुरोगा वर्तलाप्रियन्तां वज्रक्षपुरोगा शरणाप्रियन्तां धर्मिष्ठपुरोगा द्रवे देवाश्चप्रियन्तां आदित्यपुरोगा द्रवे ग्रहाप्रियन्तां विशेषन्तां विश्वाचार्याः वेदायज्ञदक्षिणाप्रियन्तां प्रपञ्चब्राह्मणाश्चप्रियन्तां विष्णुमहेश्वराश्चप्रियन्तां प्रियतां प्रियतां भगवान् नारायणः प्रियतां भगवान् स्वामी महाशयनः प्रियतां भगवान् पितामहः सत्या एता अधिजन्य कालावत्यं दाविद्यादेवसुने सामगायस ब्रह्मपुत्रे वसवनेषु शिवंसेषु एववाजी सुसमरवेद्यानमिश्रमतो रचकने भक्तमावति विश्वतो रचकने पुण्यमावदा याज्ययाजति पुत्रभयाज्यास्पुण्यो लक्ष्मेस्पुण्यावदलक्ष्मीदं भाजपुण्यालक्ष्मी धवन्त्रदे यत्पुण्यनक्षत्रं तद्वत्पुर्वेदोपभ्यशं यदा मे सूर्य उदेति नक्षत्रं हेति यावत् तत्र सूर्यो गच्छेत् तत्र जगन्नं पश्येतावत्पुरुत्कारे स्कालपुण्याः एवकृते ओन्तानि वा एतानि यमनक्षत्राणि यान्येव नक्षत्राणि तेषु पूर्वदत्कारे स्कालपुण्याः एवकृते ॐ पुण्याहं भवन्तः ब्रवन्तु ॐ पुण्याहं स्वस्तये वाजमुपप्रवामहे सोमदत्तमो नस्यस्ते बृहत्प्रोदर्मभवनस्ते दत्यादित्यासो भवन्तः
आदित्यवदेदीयः पत्ये वेदसस्यापरेन्द्रद्यां सत्यमभियज्यन्तस्वस्य वेदप्रेदोह्यज्यन्तस्वत्यज्यन्तस्त्रेन्द्रवृद्धक्रमाः स्तुनःस्पृशाविष्णवेदादित्यनस्तार्क्ष्यारिष्टानेमिहोत्तुना बृहस्पतिर्दधातुष्टो देवादिवस्कोऽन्यासहदित्रोदेवीरुद्रादिविष्टादित्यम्बन्धो रजसस्परस्तादो संवत्सरेण मृदुस्वस्तिमग्निं सह कुटुम्बाया शुद्धिर्बुद्धिर्भ्युदे क्रमणे महाजननमस्कुर्वाणाय आशीर्वदरूपेक्षमाणाय आदिष्पदे स्वस्ति भवन्तो ब्रवन्तो आदिष्पदे स्वस्तिव स्वस्ति भवन्तो ब्रवन्तो स्वस्ति अर्ध्यां स्तोमं जनयामवाजमानो मन्त्रधर्धेहोपजातो यशोरवक्नमुधिघोषमन्त्रा भूतां स्वश्रुडाकाममुद्राः सर्वा वृद्धिवृद्धनीयां वेददशप्रस्तात् भवच्छन्दो वृद्धिदोक्षणे भ्रष्टाध्यायित्र्या द्रवतोत्मोदजां परिभोजात् सर्वा वृद्धिमात्रो सर्वा वृद्धिवृद्धिनोदजय एवं वेदाध्यात्मव्यत्मसंसत्यामित्रदेवमित्रधेयन्नोऽस्तु नूनाधानविषावर्धयन्तः चतञ्जे वेमधरतश्वीराः त्रीडवे देवानां वृद्धानि त्रीडच्छन्दाग्नो सत्रीडसमदानत्रय इमे लोकाः अर्ध्यामेव तद्वीर्या येषु लोकेषु प्रतिष्ठते अर्जुं भवन्तो ब्रह्मन्दजितां वृद्धोत्सवं वृद्धिमुखनन्दसामुद्रविन्यासवृद्धिरत्वं परुषयितो नमो नमस्ते गोत्राभिवृद्धिरत्व शान्तिस्पुष्टिश्चास्तु गुणनमिगो ब्राह्मणेभ्यः समं भोक्तर्मसंवदस्तु शुचेव हत्यामृतशुचेनाग्निध्वरमुद्या अर्जेन सत्यमृतसाप आजन्धेयमार्गेष्टावकाः अग्निप्रथमस्सुचिरजप्रतिनिधिः शुचेरमिद आहूताः उदग्ने राजन्त ये रततवद्योदिगुष्यर्त्याः एतोर्मित्रवस्तवा अमृद्धोद्धेरसामनद्धोरच्छैर्वामृद्धोरागेशुद्धसिद्धाभिः द्वारगन्धा आनसिद्धोपदशोऽव्या इन्द्रसिद्धोहिनो अरविन्दोत्रादशसिद्धोवृत्राणि जिग्राससिद्धोपातिग्रासि ब्राह्मणेष्वृत्तिपदुर्देवास्पवित्रेण आत्मानमृतसदाधारेणापवाण्यस्फुटन्तवा वाटर्बोर्ड् एक्स्फुटन् राजापत्यं भक्तिं सदोद्यानपुमरणमिदं जनब्रह्मविदोपदं बोधं ब्रह्मपुरीमहेन्द्रस्वनीते सहमापरादो सोमस्वस्त्यामलसमीच्या आजनो राजः प्रवृणाभिप्रातमाजातवेदः मोचियं ज्ञापनां दिशदेवात्मजो मार्जयन्तां दक्षिणायां दिशमासा आस्पुत्रो मार्जयन्तां प्रतीक्ष्यां दिशग्रहां मार्जयन्तां निहित्यास्क्यापोपदेवनस्यो मार्जयन्तां ऊर्ध्वाय दिशेज्ञ संवत्सरो विक्रमधर्मार्जयन्तां वेदेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यो लक्ष्मीनारायणमा महेश्वरादित्यो नवग्रहस्वरूपेभ्यो स्वस्तिन्याः वाचनमन्त्रजलदक्षिणामनसोत्साह वृत्तिर्निर्जमहो संप्रतिदे नमः वास्तो अष्टे प्रतिजाते स्नानवेशमनीपो भवानः क्रमखे प्रतिदिनो धरिप्रसन्नयेधिपदे वास्तो अष्टे सुप्रजा सकुलिता देदक्षेपनिर्मजा कालप्रत्यावः क्षमयोगेब्रह्मजितिम्पादः स्वस्ते भस्तानामि महावास्तो अष्टे स्वरोपाण्या विशंसका विषयवेदनः शुभगुं शुभं स्वस्यनन्दाक्ष्यमरिष्यं महद्भूतं वायुसंदेवतानां विसरग्रामिन्द्रासवत्सुप्रहव्य स्वप्नाकुमारहेमां भूतमाङ्ग्रसंविधं च स्वस्त्यात्रयं मनसन्दाक्षं प्रेतमाणिष्मणं प्रपद्ये स्वस्तं बाधयन् भयन्नोऽस्तु शुभगुं शुभं शुभगुं शुभं पुनःहं परिहं परिवादं परिक्षमं विश्वप्नं गुरुदिबन्धं पुनः शकुने अर्घ्यदशागं प्रजस्य सर्वमक्षजातज्योतिषाम्यहं आरात्य अज्ञानस्मारात्मरगुरुत्तेरवातेऽभिवर्षो स्थिते एस्त्वनस्पदे नमस्य वनस्पते रत्नाय नमस्ते गोष्ठपतिमस्तेऽस्तु नाम हिपुंसेऽस्तिनसनसमुद्रो हिपुंसीः ज्ञानदेवसुगुणे सामकाय ब्रह्मपुत्रे वसवनेषु सकुलसकुलसुमना कल्याणमहोत्सवानुत्वेन पादवृक्षाल्या आचम्यावोङ्गेतवस्वाहा नारायणानि स्वाहा माधवानि स्वाहा गोविन्दा नमः विष्णुसहस्रनामविक्रमः वामनः त्रिधरावशेषापत्कनाभदामोदरा नमः ब्रजमनानरद्धा पुरुषोत्तमा दक्षिया नरसिंहात्मा जनार्दना उपेन्द्र हरे कृष्णाद नमः प्राणराजं या पूर्वोक्त एवं गुणविषयविष्टाया सुवेदो श्रीमान् परमसुगोत्रः वीरस्त्रस्ताविनः तेजस्सम्पूर्णता बलसिद्ध्यर्थं कल्याणमहोत्सवाङ्गत्वेन आवयो रक्षार्धो रक्षाबन्धनं करिष्ये रक्षाबन्धनदेवताभ्यो नमः ध्यायामि आवाहय वृत्रसिंहासनं पादयोस्पाद्यमस्तयोः अर्घ्यो समर्पयामि मुखे आचमनीयो समर्पयामि श्रमयामि शुद्धोदकस्थानो समर्पयामि स्त्रार्धपक्षदां समर्पयामि ज्ञानवेदार्थं पुष्पो समर्पयामि दिव्यस्त्रचन्दनो समर्पयामि पुष्पयस्पूर्यां धूपमाघ्रापयामि देवन्दर्शयामि धूपदेवानन्दर शुद्ध आचमनीयो समर्पयामि नैवेद्य ददाति ओं धूपो स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् दोर्तं त्वा सत्येन परिषञ्चामि अमृतमस्तमृता वस्तरणमसे रक्षाबन्धनदेवताभ्यो नमः कदली फलान् निवेदयामि ओं प्राणाक स्वाहा ओं अपानाक स्वाहा ओं ज्ञानाक स्वाहा ओं उदानाक स्वाहा ओं समानाक स्वाहा मध्य मध्यपाने समर्पयामि प्रतापि धानमस्य उत्तरः भोजनं समर्पयामि स्तोवृक्षाळ्यां पादवृक्षाळ्यां शुद्ध आचमनीयो समर्पयामि ताम्बूलं समर्पयामि
सुवर्णमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि अनया ध्यानावाहनाद षोडशोपचारपूजयेत् भगवान् सर्वात्मकः रक्षाबन्धनाधिष्ठानदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तु रक्षाबन्धनाधिष्ठानदेवता प्रसादो सरसा गृह्णामि नमः पार्वती रक्षाबन्धनमुहूर्त शुभमुहूर्तस्तु कल्याणमुहूर्तस्वाङ्गत्वेन सुवर्णयज्ञोपवेदधारणं करिष्ये यज्ञोपवेदाधिष्ठानदेवताभ्यो नमः ध्यायामि आवाहयामि रुद्रसिंहासनं पादयोस्पाद्यं स्तुयोर्जुभे आचमनयो समर्पयामि द्रवयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनयो समर्पयामि स्त्रार्थमक्षतां समर्पयामि ज्ञोपवेदार्थमक्षतां समर्पयामि दिव्यश्री चंदनं समर्पयामि पुष्पं समर्पयामि पुष्पैस्तूर्यामि धूपमाग्रापयामि दीपन्दर्शयामि धूपदीपान्तरे शुद्ध आचमनयो समर्पयामि नदीभेद्यमदाति ओं धूपं स्वाहा तत्सवितर्वरेण्यं भर्गो देवस्य देवी धियोजनस्पतियोजयामादो अतन्वा सत्येन परशिञ्जामि अमृतमस्तुप्रदापस्तं यज्ञोपवेदाधिष्ठानदेवताभ्यो नमः कदले बलानि वेदयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ज्ञानाय स्वाहा ओं दानाय स्वाहा ओं समानाय स्वाहा विद्यामनन्दमर्पयामि सौर्कले भदोर्कर्यामि शुद्धा आचमनयो समर्पयामि ताम्बूलो समर्पयामि सुवर्णमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि ध्यानावाहनोपचारपूजा भगवान् सर्वात्मकः यज्ञोपवेदाधिष्ठानदेवता सुप्रेता प्रसन्नामृता यज्ञोपवेदाधिष्ठानदेवता प्रसादं धरसा गृह्णामि आचमनावं स्वाहा ओं नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णुमधुसूदनाथनक्षमा वामनाथनिधराजनाभदामोदराजनामदेवाय प्रद्युम्नानिरुद्धा पुरुषोत्तमा दोक्षिया नारायणमात्मा जनार्दना उपेन्द्रहरे कृष्णाय नमः गोविन्दाय नमः विष्णुमधुसूदनाथनक्षमा वामनाथनिधराजनाभदामोदराजनामदेवा प्रद्युम्नानिरुद्धा पुरुषोत्तमा दोक्षिया नारसिंहः अच्युताय जनार्दना उपेन्द्रहरे कृष्णाय नमः यज्ञोपवेदधारणमुहूर्तस्मुहूर्तस्तु कल्याणमुहूर्तस्वाङ्गत्वेन वरान् प्रेषयिष्ये सुहृदस्समवेतान् मन्त्रवतो वरान् गृह्णयात् वीरोत्तराब्धं कन्यामृणेध्वम् इति वरान् प्रेषयति तानादिताद्वाभ्यामभिमन्त्रयेतान् अशक्मन्दाधियसानस्य दक्षिणधरेभिर्पराग्मभिषुप्रसीदतान् पुष्पाकमन्त्र अभजनजोषयत् सौम्यस्यान्धसौमबोधते संरक्षरा अर्जमसङ्गबन्धाजयभिस्सखायोगिन्दरावरेयं सपर्जमासम्भकोरणीयात् सञ्जास्पत्यगं सुयमस्तु देवाः ते कन्यादातारन्नत्वा ब्रुवते ओं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु निर्गुणनिरञ्जननिर्विकल्पधरामिलजनाख्यातपञ्चारुषेयप्रवरान्वितपरमशिवसगोत्रस्य नटेश्वरशर्मणो नत्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु निर्गुणनिरञ्जननिर्विकल्पधरामिलजनाख्यातपञ्चारुषेयप्रवरान्वितपरमशिवसगोत्रस्य सदाशिवशर्मणस्तोत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु निर्गुणनिरञ्जननिर्विकल्पधरामिलजनाख्यातपञ्चारुषेयप्रवरान्वितपरमशिवसगोत्रस्य शिवशर्मणस्तुत्राय गोब्राह्मणेभ्यो शुभं भवतु निर्गुणनिरञ्जननिर्विकल्पधरामिलजनाख्यातपञ्चारुषेयप्रवरान्वितपरमशिवसगोत्रोद्भवाय श्रीवीरेश्वरशर्मणे वराय
चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डलसाण्डिल्ये सप्ताऋषेज प्रवरान्वितकास्यवतगोत्रस्य महाशैलनत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डलसाण्डिल्ये सप्ताऋषेज प्रवरान्वितकास्यवतगोत्रस्य मन्दराजलशर्मणस्पौत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डलसाण्डिल्ये सप्ताऋषेज प्रवरान्वितकास्यवतगोत्रस्य हिमाचलशर्मणस्पुत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डलसाण्डिल्ये सप्ताऋषेज प्रवरान्वितकास्यवतगोत्रोद्भवान् श्रीभद्रकाळीनाम्नीं कन्यां लोककल्याणार्थं वृणीमहे वृणेध्वन्तस्मेदापयिष्यामि पुनः प्राणानादिम्यान् पूर्वोक्त एवं गुणविशेषणविशिष्टायां शुभदोक्रियमां पूर्वोक्तसङ्कल्पप्रकारेण सर्वेषां भक्तानां गोत्राणां विद्यमानानां आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षान् चतुर्विधपुरुषार्थपरसिद्ध्यर्थं कल्याणमहोत्सवाङ्गत्वेन वीरेश्वराभिधानमहं मधुवर्गेण पूजयिष्ये ऊर्जं प्रयच्छति तत्रास्माभिजितं कुर्वन्ति तत्पूर्जमुपविधधाप्रस्तात् राष्ट्रपतिस्याचार्या सन्देवात्मद्योषम् आपस्पाद्यादातात्राः आपस्पादावनेजने द्विषन्तं नासेन्द्रे अस्मिन्वलेन ब्रह्मवन्तस्य स्वामी वस्त्रन्दाय सहस्रपादाक्षितिर्वहवे सहस्रनाम्ने पुरुषादिशास्त्रे सहस्रकोटि ओम केशवाद स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा गोविन्दाय नमः विष्णुदेवनाथर्वत्तमा वामनात्रयधरावलिसापनाभधामोदराधर्माधर्मावस्तेवा पुरुषोत्तमाध्यक्षाय नारसिंहात्या जनार्दना उपेन्द्रहरकृष्णाय नमः भजमहोमयेन्द्रियं वीर्यं पूर्ताभ्यां प्रेरज्ञां ब्रह्मये नारायणीया वैदप्राः त्रयाभिमन्त्रियां अरहणीया आपः आमादिनेशसावर्चसा सकन्त्रिवे साधिसाच प्रियं प्रजानां गुणपतिपतिं पशूनां अञ्जला वेकदेशानियमानः विराजोदोहमसि याममवद्याय विराजा शेषं पुरस्त्वन्नियमानः उत्तरयान्मन्त्रयते समुद्रं वस्त्रेणा विश्वाङ्गनमपि गच्छता अच्छद्रः प्रजया भूया सम्मापरासे चमत्पयः अर्चत प्रार्चता एवं वस्त्राणि पे वसावसाधे यवोर्च्छद्रामन्तमो सर्गाः अवादरतमृतानि विस्वर्तेन मित्रावरोणास चेथे भद्रकाली समेत वीरेश्वर स्वामी वारी नंदीवाहन दिव्य कल्याण महोत्सव शुभसमय बंधु स्वामी वारी नमस्कరించి
माता रुद्राणां दुहिता वसो नागुश्वसादित्यानां मृतस्य नाभिः प्रणवोचं जगतशेतना जमा गामना गामतितुम्बदिष्टा प्रपदोदकन्त्रणाण्यत्तो ओमुत्सृजता अन्नं प्रोक्तपपाकं सोत्तरेण विमन्त्र्या ॐ कल्पयतेत्युच्चैः शुद्धमन्नं भूतप्रतिधाता प्राह भूतो सा विराट् तन्माक्षाय तस्कदेशीया तन्मऊर्जन्धाः ॐ कल्पयता इत्युच्चैः प्राणानाजम्या पूर्वोक्त एवं गुणविशेषणविशिष्टायां सुपदतो क्लेमान् पूर्वोक्तसङ्कल्पप्रकारेण అయ్యా కళ్యాణ వారందరూ కూడా మీ గోత్రం మీ పేరు మీ సంకల్పం ఏదైతే ఉందో ఒకసారి మనసులో చెప్పుకోండి. మీ గోత్రం చెప్పుకోండి, మీ పేరు మీ సంకల్పం ఏదైతే ఉందో ఒకసారి చెప్పుకోండి. యజమానస్కధాపుత్రకస్యాదపుత్రకస్యాదపుత్రకస్యాదపౌత్రకస్యా సభ్రాతృకస్యదబాంధవస్కృతపరివారకస్య క్షేమస్థైర్ధైర్య విజయభజాయురారోగ్యాన్ ఐశ్వర్యాభివృద్ధ్యర్థో ధర్మార్థకామమోక్షాన్ చతుర్విధపురుషార్థఫలసిద్ధ్యర్థో సకలత్రేజాభివృద్ధ్యర్థం వృత్తివ్యాపార వ్యవసాయోద్యోగ వివాహ విద్యాత సంతానాది సర్వకార్యానుకూలతాఫలసిద్ధ్యర్థో సకలత్రేజాభివృద్ధ్యర్థం కళ్యాణమహోత్సవాంగత్వేన కన్యాదానమహం కరిష్కే కన్యాదానసమయే మహాసంకల్పమంత్రపఠనం కరిష్కే అదానందవేర్యస్య భగవతా మహామృడస్కరేపదానారాయణస్య అచింత్యాశక్త్యా ప్రియమాణస్య మహాదలోకస్య మధ్యే పరిభ్రమాణానామనేకోటి బ్రహ్మాండానామేకతమే వ్యక్తావ్యక్తప్రకృతిమహదహంకార పృథివ్యా విశ్వోజవైరాకాశాద్యావృడైరావర్తే స్మృతి ब्रह्मांडखंडयोर्मध्ये आधारचित्तत्रिकोर्मवराह वैष्णवानन्दनागस्य शतक्षकाश्चदिग्गजप्रतिष्ठिते अतलवितलसुतलतलादसादपातलसप्तलोकारान् वर्तले भूलोक भूलोक जलोलोक तपोलोक सत्यलोकारा मधोभागे दक्षिणवाणजलमध्यगतमहात्मेरोदहदर्करालवर्तते महाराणाजमान भटिराजराजन्यशेषस्यान् सहस्रमणामणिमण्डलमण्डिते ऐरावतमण्डलेकवामनकुपितादर्पुष्पदन्तसारभोपसुप्रतीकाग्रे झण्डादण्डोजम्भिते अमरावत्यशोमनित्यं भवति त्रैवतशब्दवतसाद्यवति गान्धरोत्लगावति इत्यष्टौ पुण्यपरिव्राजते सकरकार्तवेदे पूर्ववृक्षिरलहरश्चन्द्राज्ञान् सत्यक्रवर्तिप्रतिष्ठते अन्नपन्नकलिङ्गात्म्येनान् भोजनपाञ्चालकोलपडजालसिम्हलपानाटपाण्डपुणस्नान् विदर्भविदयवाक्य भर्भरकेकजमोसलमण्डलकरात सोनशेरशेखरटेङ्गणमत्स्यमित्रवार्गूर्तिरमजालान्द्र सालवजय विशेषभाषा भूमिकालत्रय भाग्यरथे गोत्रमित्रपदादिपराधनृत्यनुष्ठिरोणे भीमर्थेतपवित्रारोणिकामला बहारि कावेरे कोटबाला ताम्रवर्णे विशोका कौशिके कण्डक्निवच्छप्रवरा कास्यमेजमद्रमदामः विशावते भरुणे करतोजा पुण्यतामृणेताद्यने पुण्यादे पवित्रजा दण्डकविन्ध्यकदम्बकमदृकनौषधमोदेवदारुश्वेताख्यतिसारण्यागते विस्तीर्ण लक्षायोजन विस्तीर्ण जम्बोद्वीपे भरतवर्ष इदानीं धर्मवर्तमानस्यास्य ब्रह्मणः शतपर्वतस्यायुषा पूर्वार्थं पञ्चादिनं भवति द्वितीयपरार्धे प्रथममासे प्रथमपक्षप्रक्रियायां प्रथमप्राणायामकाले पार्थिवकल्पान्तकल्पपूर्वकल्पप्रब्रह्मकल्पकल्पकल्पानामन्त्रवर्ते श्वेतवराहकल्पे अष्टाविंशन्महायुगे वर्तमानव्यावहारिकचान्द्रमणपूर्वं सङ्कल्पप्रकं सर्वेषां भक्तानां गोत्राणां विद्यमानानां आयुरारोग्यान् ऐश्वर्याभिवृद्ध्यर्थं कल्याणमहोत्सवाङ्गत्वेन गङ्गावालुकाभिः सप्तदशमण्डलपर्यन्तं कृतरास्यः वर्षसहस्रावसाने एकैकवालुकापकर्षक्रमेण सर्वरास्क्यपकर्षान् संवितकाले ब्रह्मलोके निवाससिद्ध्यर्थं ओदले सूर्यमण्डलपर्यन्तं कृतरास्यः वर्षसहस्रावसाने एकैकतिलापकर्षक्रमेण सर्वरास्क्यपकर्षान् संवितकाले ब्रह्मलोके निवाससिद्ध्यर्थं जवैश्चन्द्रमण्डलपर्यन्तं कृतरास्यः वर्षसहस्रावसाने एकैकजपापकर्षक्रमेण सर्वरास्क्यपकर्षान् संवितकाले ब्रह्मलोके निवाससिद्ध्यर्थं माशैर्ध्रुवमण्डलपर्यन्तं कृतरास्यः वर्षसहस्रावसाने एकैकभाषापकर्षक्रमेण सर्वरास्क्यपकर्षान् संवितकाले ब्रह्मलोके निवाससिद्ध्यर्थं गोलोमिभिर्नक्षत्रमण्डलपर्यन्तं कृतरास्यः वर्षसहस्रावसाने एकैकलोमापकर्षक्रमेण सर्वरास्क्यपाकर्षसंवितकाले ब्रह्मलोके निवाससिद्ध्यर्थं द्वया सह दशपूर्वेषां दशापरेषां मध्वंस्क्यानां द्रव्येषां पितॄणां नरकादित्यैः शाश्वतब्रह्मलोके निवासान् सिद्ध्यर्थं त्रिगुणीकृत अग्रिष्टोपदरात्राप्तौर्यामसान्तपनवाजपेयपौण्डरीकाश्वमेधादेशतकृतपुण्यफलावाप्त्यर्थं मम यजमानस्यान् यः जन्मनि जन्मनि राजाधिराजो भूत्वा समस्तसुखानि अनुभूयात् ततो शिवसायुज्यमवाप्त्यर्थं भद्रकाली समेत वीरेश्वरानुग्रहप्रसादेन यजमानस्य सकलस्त्रयजवृद्ध्यर्थं कल्याणमहोत्सवाङ्गत्वेन
कन्यादानमहङ्कृष्य कन्यादानसमजय परमभ्यर्च्य कन्याञ्जालं कृत्य वीरेश्वरस्वरूपस्य वरस्कितमादनं वीरेश्वरस्वरूपाय भाभ्यामिदं वां पाद्यं नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षे शिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारणैर्वः भागशः एव गन्धाः सुगन्धाः गन्धानामुपरि अलङ्कारार्धाय मे अक्षताः सन्तवक्षता सकलाराधने शोभनमस्तु कन्यां कनकसम्पन्नां कनकाभरणैर्यतां दास्यामि शम्भवे तुभ्यं ब्रह्मलोकजिगेशया कन्या मम कृतो भूजाः कन्या मे देवी पार्श्वयोः कन्या मे सर्वतो भूजाः दुग्धानान् मोक्षमाप्नुयां विश्वम्भरः पञ्चभूताः साक्षिण्यः सर्वदेवताः गौरी ममां प्रदास्यामि भक्तानां धारणाय वै गौरीं सालङ्कृतां साध्वीं सुशीलाकसुधीमते प्रेदोऽहं प्रगच्छामि धर्मकामार्थसिद्धये ॐ चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डिलशाण्डिल्याय सप्ताऋषे च प्रवरान्वितकास्य पदगोत्रस्य महाशैलनप्त्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डिलशाण्डिल्याय सप्ताऋषे च प्रवरान्वितकास्य पदगोत्रस्य मन्दराचलशर्मणस्पौत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डिलशाण्डिल्याय सप्ताऋषे च प्रवरान्वितकास्य पदगोत्रस्य हिमाचलशर्मणस्पुत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु कास्यपावत्सारणे ध्रुवरे भरे भजण्डिलशाण्डिल्याय सप्ताऋषे च प्रवरान्वितकास्य पदगोत्रोद्भवीं श्रीभद्रकाळीनाम्नीं कन्यां चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु दुर्गुणधनञ्जननिर्विकल्पधरामयधराख्यातपञ्चाऋषे च प्रवरान्विताय परमशिवसगोत्रस्य कटेश्वरशर्मणो नत्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु दुर्गुणधनञ्जननिर्विकल्पधरामयधराख्यातपञ्चाऋषे च प्रवरान्विताय परमशिवसगोत्रस्य सदाशिवशर्मणस्तोत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु दुर्गुणधनञ्जननिर्विकल्पधरामयधराख्यातपञ्चाऋषे च प्रवरान्विताय परमशिवसगोत्रस्य शिवशर्मणस्तुत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यो शुभं भवतु दुर्गुणधनञ्जननिर्विकल्पधरामयधराख्यातपञ्चाऋषे च प्रवरान्विताय परमशिवसगोत्रोद्भवाय श्रीवीरेश्वरशर्मणे वराय नमः पार्वतीपतये हर हर लोककल्याणार्थो नातिकरामे तदस्मुहूर्त रत्नाष्टकचूर्णिकां च पठित्वा अरुणाचलेश्वर से ओमध्यात्मनाथेश्वर कांचीनाथ चिदंबरेश्वर हरो श्रीकाళहस्तेश्वर महायोगेश्वर वृद्धशैलनिलय ब्रह्मेश मुक्तीश्वर श्री वीरेश विभो विभासमये कुर्वन्तु वां मंगलम् श्रीनामेश्वर जोगनाथ विदिता श्रीमद्भगवतेश्वर ज्ञानेश महामहेश्वर श्रीमद्भगवतेश्वर प्राचाराम वेश कलवते श्रीनाथ राशीश्वर वीरेश विभो विभासमये कुर्वन्तु वां मंगलम्
विश्वामित्र वसिष्ठ गौतम सुधा व्यासांगिराम अर्णवाम भारद्वाज मरीचिकन बबलः पौलस्य भूवोद्भवम् मार्कण्डेय विभण्डनारदं था देवर्षि योगीश्वर श्री वीरेश विभो विवाह समये कुर्वन्तु वां मङ्गलम् नानकुलः परितं कल्याण सम्पन्नता वेदां सुतराजिराजिरो नन्देश्वरं वीणावाद्यविशारदं सम्भेद विहस्पना श्री वीरेश विभो वो कन्या मोदकेश्वरी निलया श्री नीलकंठेश्वर श्री व्याघ्रेश्वर कुकुडेश्वरपति सोमेश भोगेश्वर पातालेश्वर धूर्मवास निलया श्री वज्रपाणेश्वर श्री वीरेश विभो विवाह समये कुर्वन्तु वां मङ्गलम् ओम सत्यष्टादसहस्राणां द्विजगुरुदैवत्यानां समस्तजगदाधार महामण्डोककोटिमज्ञसेपृथ्वीनां पुरन्दरभावकेमरुदगरुडवायुकुबेर ईशान्याशदिक्पालकानां जलदपभारदेव मुख्यदेवगणानां नारद विश्वामित्रपाराशराद्रवाल्मीकि गौतमभृगुव्यासादि महर्षीणां सीताहन्तत्कल्या द्रौपदी तारामण्डोदरी पाञ्चाली दमयन्त्यादि महापतिव्रतानां हरिश्चन्द्रनगार्तवेकविक्रमाग्रबोधराजादीन् पुण्यपुरुषाणां गंगा नर्मदा तुंगभद्रा मलापहारणे श्रीकृष्णवेणी गोदावरी भीमर्त्यादि महानदीनां जम्बोन्मकजोरदात्री दाडिम्यादि फलवृक्षाणां पुन्नागजाजी वकलकेतकी चम्पकमल्लिका माधवी मालत्यादि कुसुमानां कस्तूरी कुङ्कुमाकर गौरोजना सुगन्धानां अपरमितकरकरशुद्धरजनां अर्घजस्सामाधरण वेदानां लग्रहोत्रे काणनवां सद्वादशां सत्रिंसां सत्रिंशदंसां सगानां निरन्तरमनुकूला शुभा शोभना सर्वे ग्रहाः नक्षत्राः शुभ ఏకాదస్థానప్రదాయం సుప్రదన్నా వరదా భవంతు. అవి అందరూ కూడా పైకి లేచి నిల్చోండి. కిందన భక్తులు కూడా పైకి లేచి నిల్చోవాలి. కూర్చోండి. అయం ముహూర్త శుభముహూర్తోస్తు ముహూర్తకాలే తత్సవతే సూర్యాదీనాం నవానాం గ్రహాణాం मंगलसूत्राधिष्ठान देवताभ्यो नमः. गौरीमिमाय सर्वदुष्टदे कपदे जुपदे सा चतुष्पदे अष्टापदे नवपदे विभूषे सहस्राक्षा प्रमेव्यो मन्ये मांगल्यदेवताभ्यो नमः. ध्यायामि आवाहयामि नवरत्नखचितां सिंहासनं समर्पयामि. पादयोः पाद्यं समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनीयं समर्पयामि. स्नपयामि. अबहुष्टां विभोस्तार्वूर्जे धातरा महेरणाय चक्षते. योवस्य पदमोर्दाः तस्य भाजी तेन हंसतिर्वमातरः तस्मारङ्गमापव यस्यक्षया यजन्मदापो जनयताजरः. माङ्गल्यदेवताभ्यो नमः. शुद्धोदकाय
स्नानं समर्पयामि स्नानानन्तरं शुद्धा आचमनीयं समर्पयामि वस्त्रार्थम् अक्षतान् समर्पयामि आभरणार्थं पुष्पान् समर्पयामि दिव्यश्रीं चन्दनं समर्पयामि आयने ते परायणे दुर्वारोहन्त पुष्पणीः हरदाश्चमण्डरे एकारे समुद्रस्य गुरुहायमे अलङ्करणार्थं दूर्वाक्षतैः पूजयामि अक्षतैः पूजयामि पुष्पैः पूजयामि कुङ्कुमैः पूजयामि ॐ ह्रीं ह्रीं श्रीं श्रीमात्रे नमः भवस्य देवसमते नमः ओं सर्वस्य देवसमते नमः ओं ईशानस्य देवसमते नमः ओं वसुमतेर्देवसमते नमः ओं रुद्रस्य देवसमते नमः ओं उग्रस्य देवसमते नमः ओं भीमस्य देवसमते नमः ओं महतो देवसमते नमः माङ्गल्यदेवताभ्यो नमः यथासत्पूजान् समर्पयामि धूपमाघ्रापयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्धाय आचमनीयं समर्पयामि ओं भूर्भुवस्वः तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अर्थन्तवा सत्येन परिषिञ्जामि अमृतमस्तु मृतोपास्तरणमसि माङ्गल्यदेवताभ्यो नमः कदलीफलमेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ह्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि मृताभिधानमसि उत्तरावो समर्पयामस्तु प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाय आचमनीयं समर्पयामि ताम्बूलं समर्पयामि धाताधातॄणां भवनस्य स्पदर्देवकं सवितारमभिमादिशाहं यमं यज्ञमस्मनो वा बृहस्पतिर्देवाः पादयमानन्यर्थात् सुवर्णमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणाय नमस्कारान् समर्पयामि मया ध्यानवाहनादि षोडशोपचारबुद्ध्या च भगवती सर्वात्मकः माङ्गल्यदेवता सुप्रीता सुप्रदन्ना वरदा भवन्तु माङ्गल्यदेवता प्रसादं शिरसा गृह्णामि हर हर महादेव
मुहूर्ते मुरलीधरणमुहूर्त शुभमुहूर्तोऽस्तु आरोहणमुहूर्तजाजागमनस्क्यमानः तस्यां पुष्करमधुरादिजाने भक्तेन प्रजानयं दौषदादसा आर्द्रयारण्याहरित्रामन्धत्पुरुषं पुरुषेणसत्रः तदेतो मधुरादिजाने प्रजावृतेन हेलक्षतम् अहं गर्भमदधामोदे अहं मुक्तभवने स्वन्तः अहं प्रजा अजनयं दृढामाञ्जनभ्य अपरेशन्त्रान् पुत्रडेमापमारिणा विश्रमायर्व्यष्टितं भायर्नवैसावितोऽत्राकृतत्वसु सस्यं द्वावृता जगतो समोधार पशुमधा दैवशुभदोदमः विष्णुर्यानं जलवैतं कष्टारोपाणविंशतो आसुन्दितं प्रजापतिर्धाता गर्भन्धधातते गर्भन्धे सुनेवादे गर्भन्धे सरस्वती गर्भन्धे स्मनो देवावाधत्तां पुष्करप्रजा रण्यजे अरणेजन्नर्मन्दतोऽस्मिना तन्ते गर्भं भवामहे दशमे माससोतवे यथेजं पृथिवे महे तिष्ठन्ते गर्भमादधे एवं त्वं गर्भमादस्व दशमे माससोतवे यथा पृथिव्यन्ति गर्भाद्यौर्यथेन्द्रेण गर्भिणे वाजुर्यथा दिशां गर्भ एवं गर्भं दातुते श्रेष्ठेन रूपेणास्यां नार्यान्नवीन्यां वागो सङ्गर्भमाधे दशमे माससोतवे एतमे शपदापदशपुत्रं पुनरापदान् अस्या मे पुत्रकामाधे गर्भमाधे ह्यस्पमान यश्चयानिमृतिरेत गृहाणपुमान् पुत्रोधीयतां गर्भोऽन्नः ब्रह्मान्नादशपासो विवर्तजायतां वेदविश्वानाम् आते गर्भोजोनिमेतमां बाणयवेदुम् आवीरो जायतां पुत्रस्ते दशमास्याः करोमि ते प्राजापत्यमागर्भो योनिमेतते मनोनस्पूर्णो जायतामश्रोणोऽपि साधधीतः उपापुष्पे पुत्रो नारदम्बमान्न जायतां तानि भद्राणि बीजा अण्डशभाजनयन्तिनो यानि भद्राणि बीजा अण्डशभाजनयन्तिनः तैस्त्वमुत्रान्विन्दस्वसा मृदूर्धेन का भव कामस्समृज्यता मध्यमपराजितमेव मे यङ्कामं कामये देवतं मे वायो समर्धया अयं मुहूर्तः शुभमुहूर्तोऽस्तु अनेन कल्याणमहोत्सवे भगवान् सर्वात्मकः भद्रकाळीवीरेन्द्रदेवता सुप्रेता सुप्रदन्नावरदा भवन्तु एतद्बलं परमेश्वरार्पणमस्तु आचम्या हरे कृष्णाय नमः यज्ञस्तु महक्का
ओंकारस्तमिन्द्रस्तकं रुद्रस्तं विष्णुस्तं ब्रह्मस्तं प्रजापतिः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो परस्य महेश्वरः पाठं विश्वरूपाय वै नमो नमः ఆలయ క్షేత్ర విశేషానికి వచ్చేసరికి క్లుప్తంగా దాక్షారామంలో దక్ష ప్రజాపతి దక్షయాగం చేస్తుండగా తన కూతురైనటువంటి సతీదేవిని దక్ష ప్రజాపతి ఆ యాగానికి ఆహ్వానించకపోవడం, అయినా కూడా తండ్రి చేస్తున్నటువంటి ఉత్కృష్టమైన యాగానికి సతీదేవి వెళుతుంది. అక్కడ తండ్రి అయినటువంటి దక్ష ప్రజాపతి కూతురిని అవమానిస్తారు. పిలవని పేరంటానికి ఎందుకు వచ్చావంటూ తండ్రి చేసిన అవమానాన్ని భరించినటువంటి సతీదేవి తన యోగాగ్ని చేత కుడికాలు బొటనవేలు భూమికి రాసి అగ్ని సృష్టించుకుని ఆత్మార్పణం చేసుకుంటుంది సతీదేవి. ఈ విషయం తెలుసున్నటువంటి పరమేశ్వరుడు తన జటాజుటం నుండి ఒక పాయన తీసి వీరభద్రుని సృష్టించి దక్ష సంహారం అలాగే దక్షయాగం కూడా ధ్వంసం చేయమని చెప్పి వీరభద్రుని పంపిస్తాడు పరమేశ్వరుడు. శివుని యొక్క జటాజుటం నుండి ఆవిర్భవించినటువంటి వీరభద్రుడు శివుని యొక్క ఆజ్ఞ మేరకు ఉగ్రతాండవం చేస్తూ విలయతాండవం చేస్తూ దక్ష సంహారం అలాగే దక్షయాగం కూడా ధ్వంసం చేయడం జరుగుతుంది. అయినా కూడా ఆ వీరభద్రస్వామి వారి యొక్క ఉగ్రస్వరూపం తగ్గలేదు. అదే ఉగ్రంతో ఉన్నారు స్వామివారు. స్వామివారిని శాంతింపచేసేందుకు దేవతలు మహర్షులందరూ కూడా ప్రయత్నం చేస్తారు. విష్ణుమూర్తిని ప్రార్థన చేస్తారు, స్వామి ఆ ఉగ్ర రూపంలో ఉన్నటువంటి వీరభద్రుని ఎట్లాగైనా శాంతింపజేయాలయ్యా అని చెప్పి. అప్పుడు విష్ణుమూర్తి లక్ష్మీ నరసింహస్వామి వారి అవతారంలో ఆ వీరభద్రుణ్ణి శాంతింపచేసే ప్రయత్నం చేస్తారైనా కూడా కోటి సూర్య ప్రకాశవంతమైనటువంటి వీరభద్రుడు ఉగ్ర రూపం తగ్గలేదు. దేవతలు మహర్షులందరూ కూడా కలవరపడతారు. స్వామివారి యొక్క ఉగ్రస్వరూపాన్ని చూసి ఆయన్ని శాంతింపచేయడం కోసమని చెప్పి శతవిధాల ప్రయత్నం చేస్తూ ఆఖరి ప్రయత్నంగా అమ్మవారిని ధ్యానం చేస్తారమ్మా. ఆ వీరభద్రుని యొక్క ఉగ్రాన్ని తగ్గించనెలగన శాంతపరిచే మార్గం చూడాలని చెప్పి అప్పుడు అమ్మవారు షోడశ కళలలో ఒక కళ అయినటువంటి భద్రకాళి అమ్మవారు ఒక గాంధర్వ కన్యగా కన్యావతారం ఎత్తి దగ్గరలో ఉన్నటువంటి తటాకరణ పైకి వచ్చి ఆ ఉగ్ర రూపంలో ఉన్నటువంటి వీరభద్రుడి ముందు వచ్చి నిలబడుతుంది. వెంటనే అమ్మవారిని చూసి స్వామివారు మోహించి శాంతిస్తారు. అప్పుడు దేవతలు మహర్షులందరూ కూడా వాళ్ళిద్దరికీ గాంధర్వ పద్ధతిలో వివాహం జరిపిస్తారు. ఆ ప్రక్రియ అంతా కూడా ఈ క్షేత్రం మునిమండల క్షేత్రంలో జరిగిందని చెప్పి పురాణాలు చెబుతున్నాయి. భరద్వాజాంతర్భూత పావన బృహదౌతమి. ఈ గోదావరి తీర ప్రాంతంలో పూర్వకాలంలో
మునులు మహర్షులందరూ కూడా ఆశ్రమాలు ఏర్పాటు చేస్తుండేవారటండి. పూర్వకాలంలో ముని మండలిగా పిలువబడేది వాడుకలో మురమళ్ళగా మారింది. ఎప్పుడైతే ఆ ఉగ్ర రూపంలో ఉన్నటువంటి వీరభద్రుడికిచ్చి భద్రకాళి అమ్మవారిని గాంధర్వ పద్ధతిలో వివాహం జరిపించి శాంతపరిచారో, స్వామివారు శాంతస్వరూపుడే ఇక్కడ భద్రకాళి వీరేశ్వర స్వామివారిగా భక్తులు దర్శనమివ్వడం జరుగుతోంది. స్వామివారిని శాంతింపచేసేందుకు నిత్యం కళ్యాణం వత్సతోరణం, ప్రతిరోజు కూడా ఈ విధంగా అమ్మవారిని ఇచ్చి స్వామివారికి పెళ్లి చేయాలి, కళ్యాణం జరగాలి. లేదంటే మళ్ళీ ఆయనకి ఎక్కడ ఉగ్ర రూపం వస్తుందో అని చెప్పి ఇక్కడ జరిగే కళ్యాణ ప్రక్రియ ప్రపంచవ్యాప్తంగా ఎక్కడా కనిపించదు. అర్చకుల యక్షగానాల మధ్య వైదిక సాంప్రదాయం ప్రకారం ప్రతిరోజు కూడా ఈ విధంగా కళ్యాణం జరగాల్సిందే. పెళ్లి కాని యువతీ యువకులు, అమ్మాయిలు కానీ అబ్బాయిలు కానీ స్వామివారి కళ్యాణం జరిపించుకుంటే అతి శీఘ్రంగా వారికి వివాహం జరుగుతుందని చెప్పి ప్రగాఢ విశ్వాసం భక్తుల్లో ఉంది. ఉద్యోగం, వ్యాపారం, అన్యోన్య దాంపత్యం, విద్యా, వివాహం, సంతానం, ఆరోగ్యం, ఇలా వివిధ రకాల సంకల్పాలతో వారి వారి నక్షత్రాన్ని అనుసరించి స్వామివారి కళ్యాణం జరిపించుకుంటూ ఉంటారు. ఆలయ క్షేత్ర పాలకులుగా లక్ష్మీ నృసింహస్వామి వారు కొలువై ఉన్నారు. మరో విశేషం, స్వామివారు అమ్మవారు ఏకపీఠంపై దర్శనమివ్వడం, స్వామివారి సన్నిధిలో నిత్య పూజా కార్యక్రమాల్లో భాగంగా స్వామివారి నిజరూపలింగానికి పంచామృతాభిషేకం, ఉదయం 10 గంటల వరకు నిత్యాభిషేకాలు, 12 గంటల వరకు సర్వదర్శనంతో పాటు రాత్రి కళ్యాణం యథావిధిగా జరుగుతుంది. కళ్యాణాన్ని విచ్చేసే భక్తులు 50 మందికి దేవస్థానం వారు అన్నప్రసాదం ఏర్పాటు చేశారు. భక్తులు 50 మంది కూడా అన్నప్రసాదం స్వీకరించి వెళ్ళాలి. నిత్యం జరిగే నిత్యాన్నదాన పథకానికి విరివిగా విరాళాలు అందించి ప్రోత్సహించవలసిందిగా కోరుతూ స్వామివారి సన్నిధిలో మాస బుధోత్సవ కార్యక్రమాల్లో భాగంగా స్వామివారి జన్మ నక్షత్రమైనటువంటి ఆరుద్ర నక్షత్రం రోజున రుద్రహోమం, అమ్మవారికి ప్రీతికరమైనటువంటి పౌర్ణమి తిథి రోజున చండీ హోమం, ప్రతి మాస శివరాత్రికి 1,00,000 బిల్వార్చన కార్యక్రమాలు ప్రతి నెల కూడా జరుగుతాయి. వార్షిక బుధోత్సవ కార్యక్రమాల్లో భాగంగా వైశాఖ శుద్ధ చవితి నుండి 5 రోజుల పాటు విశేషంగా బ్రహ్మోత్సవాలు, మహాశివరాత్రి తర్వాత అంతటి పర్వదమైనటువంటి శ్రావణ మాసంలో వచ్చే మహాశివరాత్రి రోజున 1,00,000 రుద్రాక్షార్చన కార్యక్రమం, మహాశివరాత్రి మహాపర్వదనం పురస్కరించుకుని 12 పుష్కర నదీ జలాభిషేకం. మన భారతదేశంలో పుష్కరాలు జరిగే 12 నదులు గంగా, యమున, సరస్వతి, తుంగభద్ర, ప్రణీత, సింధు, కావేరి ఇత్యాది 12 నదుల నుంచి జలాలు తీసుకొచ్చి మహాశివరాత్రి రోజున విశేషంగా అభిషేకం చేయడం జరుగుతుంది. ఫిబ్రవరి 26వ తారీఖు 2025 సంవత్సరంలో జరగబోయే మహాశివరాత్రి రోజున జరగబోయే ఈ అభిషేకంలో పాల్గొనే భక్తులు 50 మంది కూడా కార్యాలయంలో కానీ దేవాదాయ ధర్మాదాయ శాఖ వారి అధికారిక వెబ్సైట్ శ్రీ వీరేశ్వర స్వామి టెంపుల్.com లేక aptemples.ap.gov.in ద్వారా నమోదు చేసుకోవలసిందిగా తెలియజేస్తూ కళ్యాణాన్ని విచ్చేసే భక్తులు 50 మందికి కూడా శ్రీ వీరేశ్వర అన్నదాన ట్రస్ట్ ద్వారా అన్నప్రసాదం ఏర్పాటు చేయడం జరిగింది. శ్రీ వీరేశ్వర అన్నదాన ట్రస్ట్కి ఆదాయ పన్ను మినహాయింపు ఇన్కమ్ ట్యాక్స్ ఎగ్జంప్షన్ సెక్షన్ 80G వర్తింపు ఉన్నందున అన్నదాన విరాళాల్లో పాల్గొనే భక్తులు 50 మంది కూడా ఏదైనా గుర్తింపు కార్డు, ఆధార్ కార్డు కానీ, పాన్ కార్డు కానీ, డ్రైవింగ్ లైసెన్స్ కానీ చూపించి అన్నదాన విరాళాల్లో పాల్గొవలసిందిగా మరొక్కసారి మనవి చేస్తూ, మీకు అందజేసిన ప్రసాదం కవర్లో లడ్డూ ప్రసాదం, అమ్మవారి కుంకుమ, తలంబరాలక్షలతో పాటు స్వామివారి ఫోటో ఉంటుంది. భక్తులు 50 మంది కూడా గమనించాలి. స్వామివారి సన్నిధి నుండి మురమళ్ళ మార్కెట్ సెంటర్ వరకు నడుచుకుంటూ వెళ్లే భక్తుల సౌకర్యార్థం దేవస్థానం వారు ఉచిత ఆటో సౌకర్యాన్ని ఏర్పాటు చేశారు. భక్తులు 50 మంది కూడా దాన్ని సద్వినియోగపరచుకోవలసిందిగా తెలియజేస్తూ కళ్యాణ మహోత్సవంలో భాగంగా బ్రాహ్మణ ఆశీర్వచనం ప్రతిరోజు కూడా స్వామివారి సన్నిధిలో జరిగే కళ్యాణ మహోత్సవంలో సుమారు 20 మంది బ్రాహ్మణుల వరకు సేవా కార్యక్రమంలో పాల్గొంటూ ఉంటారు. మీకు అందజేసిన తాంబూలంలో యథాశక్తిగా దక్షిణ నుంచి వారికి అందజేసి వారి ఆశీర్వచనం తీసుకోవలసిందిగా తెలియజేస్తూ కళ్యాణ మహోత్సవంలో భాగంగా స్వామివారికి అమ్మవారికి కట్నాలు కానుకలు సమర్పించుకునే భక్తులు ఎవరైనా ఉంటే ఇక్కడ హుండీ ఏర్పాటు చేశారు. హుండీలో సమర్పించుకోవలసిందిగా తెలియజేస్తున్నాం. అందరు బ్రాహ్మణుల తరపున 2 బ్రాహ్మణులు వస్తారు, ఆశీర్వచనం చేస్తారు. ఆ తాంబూలం వారికి అందజేయండి, వారి ఆశీర్వచనం తీసుకోండి. ఎక్కడ వారు అక్కడే కూర్చోండి. 15 నిమిషాల్లో కార్యక్రమాలన్నీ కూడా పూర్తవుతాయి. వధువు భద్రకాళీ మాత
హరుడు తగును రసమయవరుడే వధువు భద్రకాళీ మాత హరుడు తగును రసమయవరుడే వధువు భద్రకాళీ మాత మరువకు స్వామి మునుపటి రూపము కనుగొనలేవా వినపడు పదము మరువకు స్వామి మునుపటి రూపము కనుగొనలేవా వినపడు పదము వలచి వచ్చిన పడతిని కడగంట చూడవయ్యా వరుడా వలచి వచ్చిన పడతిని కడగంట చూడవయ్యా వరుడా శరదంటూ అమ్మ పిలిచింది ఆ వెలుగు స్వామి మేడ నిలిపింది శరదంటూ అమ్మ పిలిచింది ఆ వెలుగు స్వామి మేడ నిలిపింది వధువు భద్రకాళీ మాత హరుడు తగును రసమయ